मनो ज्योतिर्जुखतामाजस्य बृहस्पतिर्जयमिमन्तनो त्वरिष्ठञ्जयगुं समिमन्तधातु विश्वे देवास इह मादयन्ताम्। ॐ प्रतिष्ठा। ॐ हृदयाय नमः। ॐ अबोधग्निः समिधा जनानां प्रतिधेनुमिवायति मुभासम्मा जह्वा इव प्रभया मुज्जिहानाः प्रभानवः शिश्रतेनाकमच्छ शीर्षे स्वाहा। ॐ मूर्धानन्दिवो अरतिं पृथिव्या वैश्वानरमृत आजातमग्निं मा कविगुं सम्राज्यमतिथिं जनानामासन्ना पात्रं जनयन्त देवाः शिखायै वषट्। ॐ मर्माणि ते वर्मणा छादयामि सोमस्त्वा राजामृतेनानुवस्तां मा उरोर्वरीयो वरुणस्ते कृणोतु जयन्तं त्वानुदेवा मदन्तु। कवचाय हुम्। ॐ विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो बाहुरुत विश्वतस्पात सम्बाहुभ्यां धमति सम्पदत्रैर्ध्या वा भूमि जनयन् देव एकः नेत्रत्रयाय वौषट्। ॐ मानस्तोके तनये मान आयुखिमानो गोकुमानो अस्वे कुरीरिखः मानो वीरानुरभामिनो बधिर्रेहविगमन्तः सदमित्वा हवामहे अस्त्राय फट। ध्याये नित्यं महेशां रजतगिरिनिभां चारुचन्द्रावतंसां रत्नाकल्पोज्ज्वलाङ्गं परशुमृगवराभीतिहस्तं प्रसन्नं पद्मासेनं समन्तात् स्तुतममरगणैर्व्याघ्रकृतिं वसानं विश्वाद्यं विश्ववन्द्यं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रं नमः पार्वतीपतये हर हर महादेव। हरिः ॐ मा गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वसो मम आहमजानि गर्भधमा त्वमजासि गर्भधमा गायत्री त्रिष्टुप् जगति अनुष्टुप् पङ्क्त्या सह बृहत्स्निहा ककुप्सूचिभिः सम्यन्तु त्वा द्विपदा चतुपदास्त्रिपदा षट्पदाः विछन्दा षट्छन्दाः सूचिभिः सम्यन्तु त्वा सहस्तोमाः सह छन्दस आवृतः सह प्रमारिखयः सप्तदैव्याः पूर्वेकां पन्थामनुदृश्य धीरा अन्वालेभिरे रथ्यो नरस्मिन्ना जज्जाग्रतो दूरमुदैति दैवं तदुसुप्तस्य तथैवैति दूरङ्गमं ज्योतिखां ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माण्यपसो मणिखिणो ये कृण्वन्ति विदधे कुधीराः जदपूर्वं जक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यत्प्रज्ञानमुत चेतो धृतिश्च ज्योतिरन्तरमृतं प्रजासु यस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु येनेदं भूतं भुवनं भविकृत्परिगृहीतममृतेन सर्वं मा येन व्यस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् ऋचः सामजर्योगुं के यस्मिन् प्रतिष्ठिता रथना भाविवाराः यस्मिन्। तस्मिंश्चित्तगुं सर्वमोतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु सुखारतिरस्वानिव जन्मनुख्याने नीयतेभिः इव हृत्प्रतिष्ठं च दजिरं च विष्ठं तन्मे मनः शिवसङ्कल्पमस्तु। हरिः ॐ मा सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपातः भूमिगुं सर्वतस्कृतवात्यधिष्ठदशाङ्गुलं मा पुरुष एवेदगुं सर्वं जद्भूतं च भाव्यं मा उतामृतत्वस्येषा नो जदन्नेनातिरोहति एतावानस्य महिमातो जायास्य पुरुषः पादोऽस्य विश्वा भूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्व उदैत् पुरुषः पादोऽस्येह भवत् पुनः ततो विघ्नं विक्रामशासनानसने अभि ततो विराड जायत विराजो अधिपुरुषः स जातो अत्यरिचत पश्चात् भूमिमतो पुरः तस्माद् सर्वहुतः संमृगं बृहदाज्यं पशुस्ताशकरे वायव्यानारण्या ग्राम्याश्च तस्माद् सर्वहुतरिचः सामानि जजिरे छन्दांसि जजिरे तस्माद्यजुस्तस्मादजायत तस्माद् स्वा अजायन्त जेकेशो भयादतः गावो हजजिरे तस्माज्जाता अजावयः तञ्जयं बर्हिः प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्यारिखयसजे जत्पुरुषं व्यदधुः कतिधा व्यकल्पयन् मुखं किमस्यासीत् किं बाहु किमोरुपादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरु तदस्य यद्वैश्यः पद्भ्यां शूद्रो अजायत चन्द्रमा मनसो जातचक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्या आसीदन्तरिक्षगुं शीर्ष्णोद्यौः समवर्तत पद्भ्यां भूमिर्दिशः श्रोत्र तथा लोकान् अकल्पयन् चत्पुरुषेण हविखा देवाज्यमतन्वत वसन्तोऽस्यासीदाज्यङ्घ्रीक्मैद्मः सर्दविः सप्तास्यासन् परिधयश्रीः सप्तसमिधाः कृताः देवाजद्यन्तन्वाना अवध्नन् पुरुषं पशुं मा जज्येन जज्यमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्न तेहनाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः संवृतः पृथिव्यैरसा च विश्वकर्मणः समवर्तताग्रे तस्य तुष्टा विदधद्रूपमेति तन्मत्स्य देवत्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तमादित्यवर्णं तमसः परस्तात् तमेव विदित्वाति मृत्युमेति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरास्तस्मिन् हतस्त्रिभुवनानि विश्वाजो देवेभ्य आतपति जो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्राह्मणे रुचं ब्राह्मं जनयन्तो देवा अग्रे तदब्रुवन्नाजस्त्वैवं ब्राह्मणो विद्यातस्य देवा असन्वसे श्रीश्च ते लक्ष्मीश्च पत्न्या बहोरात्रे पार्श्वे नक्षत्राणि रूपमस्ति नव्यात्रं इष्णान्निघाणामुम्बैखाण सर्वलोकं मयिखाण। हरिः ॐ मा आसुः सिसानो वृकभो न भीमो घनाघनः क्षोभणश्चर्घणीनां मा सङ्क्रन्दनो निमिख एकवीरः शतगुंसेना अजयसाकमिन्द्रः सङ्क्रन्दनेन निमिखेन विष्णुना चित्कारेण दुष्यवनेन विष्णुना तदिन्द्रेण जयत तत्सहध्वं जुधो नर इकुहस्तेन विष्णुना स इकुहस्तैः सनिखङ्गिभिर्वसि सगुं सृष्टा सयुध इन्द्रो गणेन सगुं सृष्टि सोमपाबाहु सद्विग्रधन्वा प्रतिहिताभिरस्ता बृहस्पते परिधीया रथेन रक्षोहा मित्राम् अपबाधमानः प्रभञ्जं सेनाः प्रमिणो जुधा जयन्नस्माकमेद्यवितारथानां मा बलवीर्याय स्थविरः प्रवीरः सस्वान्वाजी सहमान उग्रः अभिवीरो अभिसत्वासहो जाचैत्रमिन्द्ररथमातिष्ठ गोवित गोत्रभिदं गोभिदं वज्रबाहुञ्जयन्तमज्मप्रमृणन्तमोजसा इमगुं सजाता अनुवीरयध्वमिन्द्रगुं सखायो अनुसगुं रवध्वम् अभिगोत्राणि सहसा गाहमानो दयो वीरः शतमन्युरिन्द्रः दुश्यवनः पृतनाखाडयुध्योऽस्माकगुं सेना अवतु प्रयुत्सु इन्द्र आसान्येता बृहस्पतिर्दक्षिणा जयः पुर एतु सोमः देवसेनानामभिभञ्जति नाञ्जयन्ति नामरुतो जन्त्वग्रह्म इन्द्रस्य विष्णो वरुणस्य राज्य आदित्यानां मरुतागुं सर्द उग्रह्म महामनसां भुवनच्यवानां गोखो देवानां जयतामुदस्तात उदरिखयमघवन्नायुधानुसत्त्वनां मामकानां मनागुंसि उद्वित्रहन् वाजिनां वाजिनानुद्रथानां जयतां जन्तु गोखाः अस्माकमिन्द्रः समृते कुर्वजे कुस्माकं जाइकवस्ता जयन्तु अस्माकं वीरा उत्तरे भवन्तस्मा उदेव अवताहवेखु अमेकाञ्चितं प्रतिलोभयन्ति गृहाणाङ्गानप्वे परेहि अभिप्रेहि निर्दहर्त्सु शोकैरन्धेन मित्रास्तमसा सचन्तां मा अवसृष्टा परापत सर्वे ब्रह्मसगुंसिते गच्छा मित्रान् प्रपद्यस्व मामि खाङ्कञ्चनोचिखः प्रेता जयता नर इन्द्रो वः सर्मजच्छतु उग्रावः सन्तु बाहवो नादिज्ञा यथा सथ असौ जासेना मरुतः परेघामव्यैति न ओजसा स्पर्धमाना ताङ्गुहत तमसा पव्रतेन जधामि अन्यो अन्यन्न जानन्न यत्र बाणाः सम्पतन्ति कुमारा विशिखा इव तन्न इन्द्रो बृहस्पतिरदितिः सर्मजच्छतु विश्वाहा सर्मजच्छतु मर्माणि ते वर्मणाच्छादयामि सोमस्त्वा राजामृतेनानुवस्तां मा उरोर्वरीयो वरुणस्ते कृणोतु जयन्तं त्वानुदेवा मदन्तु। हरिः ॐ मा बिभ्राट् बृहत् पिबतु सौम्यं मध्वायुर्दधद्यपता वविहृतं मा वातजूतो जो अविरक्षतित्मना प्रजाः पुपोख पुरुधा विराजति उदुत्यञ्जातवेदसन्देवं वहन्ति केतवः दृशे विश्वाय सूर्यं मा जेना पावकचक्षसा पुरण्यन्तञ्जना अनु त्वं वरुण पश्यसि दैव्यावद्वर्जो आगतगुं रथेन सूर्यत्वचा मध्वाजयगुं समञ्जाते तं प्रत्नथायं वेनश्चित्रं देवानां मा तं प्रत्नथा पूर्वथा विश्वते मथा ज्येष्ठतातिं वरेकदगुं स्वर्विदं मा प्रतीचीनं वृजनन्दोहसे धुनिमा सुञ्जयन्तमनुया सुवर्धसे अयं वेनश्चोदयत् कृष्णिगर्वा ज्योतिर्जरायुर्रजसो विमाने इममपागुं सङ्गमे सूर्यस्य शिशुन्न। न विपरामतिभिरिहन्ति चिद्रं देवानामुदगाधनेकं चक्षुर्मित्रस्य वरुणस्याग्नेः आप्राद्या वा पृथिवी अन्तरिक्षगुं सूर्य आत्मा जगतस्तुखश्च आनैडाभिर्विदते सुषस्ति विश्वानरः सविता देव एतु अपि यथा जुवानो मत्स्यथानो विश्वं जगदभिपित्वे मनीखा जगच्च विद्रहन्नुदगा अभिसूर्य सर्वन्तरिन्द्रते वसि तारणिर्विश्वदर्शतो ज्योतिकृदसि सूर्य विश्वमाभासि रोचनं माता सूर्यस्य देवत्वं तन्महित्वं मध्याकर्तोर्विततगुं सञ्जभार जदेदयुक्तहरितः सदस्तादाद्रात्रि वासस्तनुते श्रीमस्मै तन्मित्रस्य वरुणस्याभिचक्षे सूर्यो रूपं कृणुते द्यौरूपस्ते अनन्तमन्यदृशदस्य पाजः कृष्णमन्यधरितः संभरन्ति नमः असि सूर्यवरादित्यमः असि महस्ते सतो महिमा पनस्यते धा देव महा असि सूर्यस्रवसा महा असि सत्रा देव महा असि मन्ना देवानां सूर्यः पुरोहितो विभुज्योतिरदाभ्यं माश्रायन्त इव सूर्यं विश्वेदिन्द्रस्य भक्षता वसूनि जाते जनमान ओजसा प्रतिभागन्नदीधिमा अद्या देवा उदिता सूर्यस्य निरगुंहसः पिपृता निरवध्यात तन्नो मित्रो वरुणो मा महन्तामदितिः सिन्धुः पृथिवी उदद्यौः आकृष्णेन रजसा व्रतमानो निवेशयन्नमृतं मत्यं च हिरण्ययेन सविता रथेन देवो जाति भुवनानि पश्यान्न। हरिः ॐ भूर्भुवः स्वः नमस्ते रुद्रमन्यव उतोत इखवे नमः बाहुभ्यामुत ते नमः जाते रुद्रशिवा तनूरघोरा पापकासिनी तया नस्तन्वा सन्तमया गिरिसन्ताभिचाकसीः जामि गुङ्गिरिसन्तस्ते बिभर्त्यस्तवे शिवाङ्गिरित्रतां कुरु माहि गुंसीः पुरुषं जगता शिवेन वचसा त्वां गिरिसा च वदामसि जतानः सर्वमिज्जगदक्ष्मगुं सुमना असता अद्यवोच्चदधिवक्ता प्रथमो दैव्यो भिखक अहिश्च सर्वाञ्जं भयः सर्वाश्च जातु धान्यो दराचिः परासुव असौ जसाम्रो अरुण उत बभ्रुः सुमङ्गलः जे चैनगुं रुद्रा अभितो दिक्षु श्रिताः सहस्रसो वैखा गुंहेड ईमहे असौ जो वसर्पतिनीलग्रीवो विलोहितः उतैनङ्गोपा अधिसृन्नधिसृन्नुदहार्जः सदिष्टो मिडयाति नः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीढुके अथो जे अस्य सत्वानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनस्तमुभयोर्राज्ञोर्ज्यां जाश्च ते हस्त इखवः पराता भगवो वप विजयन्धनुः कपर्दिनो विशल्यो बाणवा उत अनेसन्नस्य जा इखव आभुरस्य निखङ्गधिः जाते तिर्मीढुष्टमहते बभूवते धनुः तयास्मान् विश्वतस्तमयक्ष्मया परिभुजा परिते धन्वनो हेतिरस्मान् वृणतु विश्वतः अथो जयखुदिस्तवारे अस्मन्निधेहितं मा अवतत्यधनुष्ट्वगुं सहस्राक्षसते खुदे निशीर्जशल्यानामुखा शिवो नः सुमना भवन् नमस्त आयुधाय नातताय धिष्णवे उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने मानो महान्तमुतमानो अभगं मान उक्षन्तमुतमान उक्षितं मा मानोऽवधीः पितरं मोतमातरं मानः प्रियास्तन्वो रुद्ररीरिखः मानस्तोके तनये मान आयुखि मानो गोकुमा। मानो अस्वे कुरीरिखः मानो वीरानुद्रभामिनो वधिर्हविगमन्तः सदवित्वा हवामहे नमो हिरण्यबाहवे सेनान्यधिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सक्पिञ्जराय द्विखीमते पथीनां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो बभ्रुषाय व्याधिने नानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय ततायिने चैत्राणां पतये नमो नमः सूताय हन्त्यै वनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृताय औषधीनां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नम उच्चैर्गोखाय क्रन्दयते पत्तीनां पतये नमो नमः कृष्णाय तया धावते सत्त्वानां पतये नमो नमः सहमानाय निव्याधिन आव्याधिनीनां पतये नमो नमो निकङ्गिणे ककुभायस्तेनानां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निकङ्गिन इकुदिमते तस्कराणां पतये नमो नमः श्रीकायभ्यो जिघागुंसद्भ्यो मुष्णतां पतये नमो नमो श्रीमद्भ्यो नक्तञ्चरद्भ्यो विकृन्तानां पतये नमः नम उष्णे घिणे गिरिचराय कुरुञ्चानां पतये नमो नम इकुमद्भ्यो धन्वायुभ्यश्चवो नमो नम आतन्वानेभ्यः प्रतिदधानेभ्यश्चवो नमो नम आयच्छद्भ्यो सद्भ्यश्चवो नमो नमो विसृजद्भ्यो विद्यद्भ्यश्चवो नमो नमः स्वपद्भ्यो जागृद्भ्यश्चवो नमो नमः शयानेभ्य आसीनेभ्यश्चवो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्चवो नमो नमः सभाभ्यः सभापतिभ्यश्चवो नमो नमो स्वेभ्यो स्वपतिभ्यश्चवो नमो नम आव्याधिनेभ्यो विविधयन्तिभ्यश्चवो नमो नम उग्णादस्त्रिगुंहतिभ्यश्चवो नमो नमो गणेभ्यो गणपतिभ्यश्चवो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्चवो नमो नमो गृत्सेभ्यो गृत्सपतिभ्यश्चवो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्चवो नमो नमः सेनाभ्यः सेनानिभ्यश्चवो नमो नमो रथ्यो अरथेभ्यश्चवो नमो नमः क्षत्रिभ्यः सङ्गृहेतृभ्यश्चवो नमो नमो महद्भ्यो अर्भकेभ्यश्चवो नमः नमस्तक्षभ्यो रथकारेभ्यश्चवो नमो नमः कुलालेभ्यः कर्मारेभ्यश्चवो नमो नमो निखादेभ्यः पुञ्जिष्ठेभ्यश्चवो नमो नमः स्वनिभ्यो मृगयोभ्यश्चवो नमो नमः स्वभ्यः स्वपतिभ्यश्चवो नमो नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च विप्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशयाय च शिपिविष्टाय च नमो मेडुष्टमाय च कुमते च नमो ह्रस्वाय च वामनाय च नमो भ्रियते च परिखीयसे च नमो वृद्धाय च समृद्धे च नमो ग्र्याय च प्रथमाय च नम आसवे च जिराय च नमः शीघ्राय च शीभ्याय च नम ऊर्म्याय च वस्वन्याय च नमो नादेयाय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगर्भाय च नमो जघन्याय च बुध्न्याय च नमः सोभ्याय च प्रतिसर्जाय च नमो जाम्याय च क्षेम्याय च नम। नमः श्लोक्याय चावसान्याय च नम उर्वर्जाय च खल्याय च नमो वन्याय च गच्छाय च नमः स्रवाय च प्रतिस्रवाय च नम आसुखेनाय च सुरथाय च नमः सूराय चावभेदिने च नमो बिल्मिने च कवचिने च नमो वर्मिणे च वरूथिने च नमः श्रुताय च श्रुतसेनाय च नमो धुन्धुर्याय च हनन्याय च नमो धिष्णवे च प्रमिषाय च नमो निखङ्गिणे च खुदिमते च नमस्तीक्ष्णे खवे च युधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पत्याय च नमः काट्याय च निप्याय च नमः कुल्याय च सरस्याय च नमो नादेयाय च वैसन्ताय च नमः कूप्याय च वक्याय च नमो विद्याय च तप्याय च नमो मेघ्याय च विद्युत्याय च नमो वर्ख्याय च वर्ख्याय च नमो वात्याय च रेक्ष्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय चारुणाय च नमः सङ्गवे च पशुपतये च नम उग्राय च भीमाय च नमो ग्रेवधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः सम्भवाय च मयो भवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः पार्जाय च वार्जाय च नमः प्रतरणाय चोत्तरणाय च नमस्तीत्याय च कुल्याय च नमः सख्याय च फेन्याय च नमः सिकत्याय च प्रवाच्याय च नमः किगुंशिलाय च क्षयणाय च नमः कपर्दिने च पुलस्तये च नमः इहिन्याय च प्रपद्याय च नमो विजयाय च गोष्ठ्याय च नमस्तल्प्याय च गेज्याय च नमो हृदयाय च निवेक्प्याय च नमः काट्याय च गवरेष्ठाय च नमः सुख्याय च हरित्याय च नमः पागुंसव्याय च रजस्याय च नमो लोप्याय चोलप्याय च नमः ऊर्व्याय च सूर्व्याय च नमः पर्णाय च पर्णसदाय च नमः उद्गुरमाणाय च विघ्नते च नमः आखिदते च प्रखिदते च नमः इकुकृद्भ्यो धनुकृद्भ्यशवो नमो नमो वः किरिकेभ्यो देवानागुहृदेभ्यो नमो विचिन्वत्केभ्यो नमो विक्षिणत्केभ्यो नम आनिरतेभ्यः द्रापे अन्धसस्पदे दरिद्रनीललोहित आसां प्रजानामेकां पशूनां भेर्मां किञ्चना ममता इमा रुद्राय तवसे कपदिने क्षयद्वीराय प्रभरामहे मतिः जता समसद्विपदे चतुर्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरं मां जाते रुद्रशिवा तनुः शिवा विश्वाहा भेखजी शिवा रुद्रस्य भेखजी तया नो मिडजीवसे परिणो रुद्रस्य हेतिर्विणक्तु परित्वे खस्य दुर्मतिरगायोः अवस्थिरा मघवद्वस्तनुकमेढ्वस्तोकाय तनयाय मृदा मेढुष्टमशिवतमशिवो नः सुमना भव परमे वृक्ष आयुधन्निधाय कृतिं वसान आचर पिनाकं बिभ्रदा गहि विकृतविलोहित नमस्ते अस्तु भगवः जास्ते सहस्रगुंहेतयोन्यस्मन्निव पन्तु ताः सहस्राणि सहस्रशो बाहोस्तव हेतयः तासामीशानो भगवः पराचीना मुखाकृति असङ्ख्याता सहस्राणि जे रुद्रा अधिभूम्यां माते कागुं सहस्रयोजने वधन्वानि तन्मसि अस्मिन् महत्यर्णवे तरिक्षे भवा अधिते कागुं सहस्रयोजने वधन्वानि तन्मसि नीलग्रीवाः शितिकण्ठादिवगुं रुद्रा उपसिताः ते कागुं सहस्रयोजने वधन्वानि तन्मसि नीलग्रीवाः शितिकण्ठाः सर्वा अधः क्षमाचराः ते कागुं सहस्रयोजने वदन्वानि तन्मसि जे वृक्षे कुशग्विञ्जरा नीलग्रीवा विलोहिताः ते कागुं सहस्रयोजने वदन्वानि तन्मसि जे भूतानामधिपतयो विशिखासः कपर्दिनः ते कागुं सहस्रयोजने वदन्वानि तन्मसि जे पदां पतिरक्षय। शैलभृदा आयुर्जुधा ते काकुसहस्रयोजने वधन्वानि तन्मसि जे तीर्थानि प्रचरन्ति श्रीकाहस्तानि खङ्गिणः ते काकुसहस्रयोजने वधन्वानि तन्मसि जेने कुब्जन्ति पात्रे कुपिबतो जनान्न ते काकुसहस्रयोजने वधन्वानि तन्मसि जयेतावन्तस्य भूयागुंसस्य दिशो रुद्राभितस्थिरे ते काकुसहस्रयोजने वधन्वानि तन्मसि नमोऽस्तु रुद्रेभ्यो जे दिवि जे कां तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो वन्तु तेनो मृडयन्तु ते जन्विग्मौजशनो द्वेष्टितमेखाञ्जं मे दद्मः नमोऽस्तु रुद्रेभ्यो जेऽन्तरिक्षे जे कां वातैकवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो वन्तु तेनो मृडयन्तु ते जन्दिग्मोजशनो द्वेष्टितमेकाञ्जं मे दद्मः नमोऽस्तु रुद्रेभ्यो जे पृथिव्यां जे घामन्नमिकवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो वन्तु तेनो मृडयन्तु ते जन्दिग्मोजशनो द्वेष्टितमेकाञ्जं मे दद्मः। हरिः ॐ मा वयगुं सोमव्रते तव मनस्तनु कुबिव्रतः प्रजावन्तः सचेमहि एकते रुद्रभागः सहस्राम्बिकया तञ्जुखसु स्वाहैकते रुद्रभाग आकुस्ते पशुः अवरुद्रमधीमह जपदेवन्त्र्यम्बकं मा यथा नो वस्य संस्कर्द्यथा नः श्रेयसस्कर्द्यथा नो व्यवसाय यात भेखजम भेखजङ्गवे स्वाय पुरुखाय भेखजं मा सुखं मेघाय मेघ्यै त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं मा उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् त्र्यम्बकं यजामहे सुगन्धिं पतिवेदनं मा उर्वारुकमिव बन्धनादितो मुक्षीयमामुतः एतत्ते रुद्रावसन्तेन परो मुजवतोतीः अवततधन्वा पिनाकावसः कृत्तिवासा अहिगुंसन्नः शिवोतीः त्रायुखञ्जमदग्नेः कश्यपस्य त्रायुखं मा जदेवे कुत्रायुखं तन्नो अस्तु त्रायुखं मा शिवो नाम स्वधितिस्ते पिता नमस्ते अस्तु माहिगुंसीः निवर्तयाम्यायुखेन्नाद्याय प्रजननाय रायस्पोखाय सुप्रजास्त्वाय सुवीर्याय। हरिः ॐ मा उग्रस्य भीमश्च ध्वान्तश्च धुनिश्च सासवाश्चाभियुगवाच विक्षिपः स्वाहा अग्निगुं हृदयेन शनिगुं हृदयाग्रेण पशुपतिं कृष्णहृदयेन भवं जग्ना सर्वं मतस्नाभ्यामीशानं मन्युना महादेवमन्तः परसव्येनो ग्रन्देवं वनिष्ठुना वसिष्ठानुः सिंगिनिकोसा उग्रं लोहितेन मित्रगुं सौवृतेन रुद्रं दौर्वृतेनेन्द्रं प्रक्रीडेन मरुतो बलेन साध्यान् प्रमुदा भवस्य कण्ठगुं रुद्रस्यान्तः पार्श्व्यं महादेवस्य जगत्सर्वस्य वनिष्ठुः पशुपतेः पुरीतत लोमभ्यः स्वाहा लोमभ्यः स्वाहा त्वचे स्वाहा त्वचे स्वाहा लोहिताय स्वाहा लोहिताय स्वाहा मेदोभ्यः स्वाहा मेदोभ्यः स्वाहा मागुंसेभ्यः स्वाहा मागुंसेभ्यः स्वाहा स्नावभ्यः स्वाहा स्नावभ्यः स्वाहा स्तभ्यः स्वाहा स्तभ्यः स्वाहा मजभ्यः स्वाहा रेतसे स्वाहा पायवे स्वाहा आयासाय स्वाहा प्रायासाय स्वाहा संजासाय स्वाहा वियासाय स्वाहोद्यासाय स्वाहा शुचे स्वाहा शोचते स्वाहा शोचमानाय स्वाहा शोकाय स्वाहा तपसे स्वाहा तप्यते स्वाहा तप्यमानाय स्वाहा तप्ताय स्वाहा कर्माय स्वाहा निष्कृत्यै स्वाहा प्रायश्चित्यै स्वाहा भेकजाय स्वाहा जमाय स्वाहा अन्तकाय स्वाहा मृतवे स्वाहा ब्रह्मणे। ब्रह्मणे स्वाहा ब्रह्महत्यायै स्वाहा विश्वेभ्यो देवेभ्यः स्वाहा द्यावा पृथिवीभ्यागुं स्वाहा। हरिः ॐ मा वाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसिद्धिश्च मे धीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रवश्च मे श्रुतिश्च मे ज्योतिश्च मे स्वश्च मे जज्येन कल्पन्तां मा प्राणश्च मे पानश्च मे व्यानश्च मे सुश्च मे चितं च म आधीतं च मे वाक् च मे मनश्च मे चक्षुश्च मे श्रोत्रं च मे दक्षश्च मे बलं च मे जज्येन कल्पन्तां मा ओजश्च मे साश्च म आत्मा च मे तनुश्च मे शर्म च मे वर्म च मे गानि च मे स्थीनि च मे परुगुंकि च मे शरीराणि च म आयुश्च मे जरा च मे जज्येन कल्पन्तां मा ज्येष्ठ्यं च म आधिपत्यं च मे मन्युश्च मे भामश्च मे मश्च मे वश्च मे जेमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे वर्गिमा च मे द्राघिमा च मे वृद्धं च मे वृद्धिश्च मे जज्येन कल्पन्तां मा सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे विश्वं च मे महश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिक्यमानं च मे सूतं च मे सुकृतं च मे जज्येन कल्पन्तां मा ऋतं च मे मृतं च मे यक्ष्मं च मे नामयच्च मे जीवातुश्च मे दीर्घायुत्वं च मे नमित्रं च मे भयं च मे सुखं च मे शयनं च मे सुखाश्च मे सुदिनं च मे जज्येन कल्पन्तां मा जन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे माश्च मे संविच्च मे ज्ञात्रं च मे सुश्च मे प्रसूश्च मे क्षीरं च मे लयश्च मे जज्येन कल्पन्तां मा सं च मे मयश्च मे प्रियं च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भगश्च मे द्रविणं च मे भद्रं च मे श्रेयश्च मे वसीयश्च मे जसश्च मे जज्येन कल्पन्तां मा ऊप च मे सूनृता च मे पयश्च मे रसश्च मे घृतं च मे मधु च मे सदृश्च मे सपीतिश्च मे कृतिश्च मे वृष्टिश्च मे चैत्रं च म औद्भिर्यं च मे जज्येन कल्पन्तां मा रयिश्च मे रायश्च मे पुष्टं च मे पुष्टि च मे विभु च मे प्रभु च मे पूर्णं च मे पूर्णतरं च मे कुयवं च मे चितं च मे नं च मे चु च मे जज्येन कल्पन्तां मा वितं च मे वेद्यं च मे भूतं च मे भविक्य च मे सुगं च मे सुपद्यं च मर्दितं च मर्दिश्च मे कृतं च मे कृतिश्च मे मतिश्च मे सुमतिश्च मे जज्येन कल्पन्तां मा व्रीहयश्च मे जवाश्च मे माखाश्च मे तिलाश्च मे मुद्गाश्च मे खल्वाश्च मे प्रियङ्गवश्च मे नवश्च मे श्यामाकाश्च मे नीवाराश्च मे गोधूमाश्च मे मसूराश्च मे जज्येन कल्पन्तां मा अस्मा च मे मृत्तिका च मे गिरयश्च मे पर्वताश्च मे सिकताश्च मे वनस्पतयश्च मे हिरण्यं च मे यश्च मे श्यामं च मे लोहं च मे सीसं च मे त्रपु च मे जज्येन कल्पन्तां मा अग्निश्च म आपश्च मे विरुदश्च म ओघरश्च मे कृष्टपश्याश्च मे कृष्टपश्याश्च मे ग्राम्याश्च मे पशव आरण्याश्च मे वितं च मे वितिश्च मे भूतं च मे भूतिश्च मे जज्येन कल्पन्तां मा वसु च मे वसतिश्च मे कर्म च मे शक्तिश्च मे अर्थश्च म एमश्च म इत्या च मे गतिश्च मे जज्येन कल्पन्तां मा अग्निश्च म इन्द्रश्च मे सोमश्च म इन्द्रश्च मे सविता च म इन्द्रश्च मे सरस्वती च म इन्द्रश्च मे पूषा च म इन्द्रश्च मे बृहस्पतिश्च म इन्द्रश्च मे जज्येन कल्पन्तां मा मित्रश्च म इन्द्रश्च मे वरुणश्च म इन्द्रश्च मे दाता च म इन्द्रश्च मे त्वष्टा च म इन्द्रश्च मे मरुतश्च म इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे जज्येन कल्पन्तां मा पृथिवी च म इन्द्रश्च मे तरिक्षं च म इन्द्रश्च मे द्यौश्च म इन्द्रश्च मे समाश्च म इन्द्रश्च मे नक्षत्राणि च म इन्द्रश्च मे दिशश्च म इन्द्रश्च मे जज्येन कल्पन्तां मा अगुंसु च मे रश्मिश्च मे दाभ्य च मे धिपतिश्च म उपागुंसु च मे तर्जामश्च म ऐन्द्रवायवश्च मे मैत्रावरुणश्च म आश्विनश्च मे प्रतिपस्तानश्च मे शुक्रश्च मे मन्थी च मे जज्येन कल्पन्तां मा आग्रहणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च म ऐन्द्राग्नश्च मे महावैश्वदेवश्च मे। मरुत्वतीयाश्च मे निष्कैवल्यश्च मे सावितश्च मे सारस्वतश्च मे पात्नीवतश्च मे हारियोजनश्च मे येन तामासुचश्च मे चमसाश्च मे वायव्यानि च मे द्रोणकलशश्च मे ग्रावाणश्च मे दिखवणे च मे पूतभिच्च म आधवनीयश्च मे वेदिश्च मे बर्हिश्च मे बविध च मे स्वदाकारश्च मे जयेन कल्पन्तां मा अग्निश्च मे घर्मश्च मे अर्कश्च मे सूर्यश्च मे प्राणश्च मे स्वमेधश्च मे पृथिवी च मे दितिश्च मे दितिश्च मे द्यौश्च मे ङ्गुलयः सत्वरयो दिशश्च मे जयेन कल्पन्तां मा व्रतं च मरितवश्च मे तपश्च मे संवत्सरश्च मे होरात्रे उर्वशी बृहदरथन्तरे च मे जयेन कल्पन्तां मा एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च मे एकादश च मे त्रयोदश च मे पंचदश च मे सप्तदश च मे नवदश च मे एकविंशतिश्च मे त्रयोविंशतिश्च मे पंचविंशतिश्च मे पंचविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे जयेन कल्पन्तां चतस्रश्च मे षौ च मे अष्टौ च मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशच्च मे खट्त्रिंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे अष्टाचत्वारिंशच्च मे जयेन त्रैविश्च मे द्वितीयवाच्च मे द्वितीयौहि च मे पञ्चाविश्च मे त्रिवत्स मे त्रिवत्सात मे तुर्जवाच्च मे तुर्जौहि च मे जयेन कल्पन्तां मा पश्चवाच्च मे पष्टौहि च म उक्साच्च मे वसाच्च म ऋकवश्च मे वेहश्च मे नड्वाश्च मे धेनुश्च मे जयेन कल्पन्तां मा वाजाय स्वाहा प्रसवाय स्वाहा पिजाय स्वाहा कृतवे स्वाहा वसवे स्वाहा पतये स्वाहा नेमुधाय स्वाहा मुग्धाय वैनगुंसिनाय स्वाहा विनगुंसिन आन्त्यायनाय स्वाहा अन्त्याय भुवनाय स्वाहा भुवनस्य पतये स्वाहा अधिपतये स्वाहा प्रजापतये स्वाहा इयन्ते रान्मित्राय जनतासि जमन ऊर्जे त्वा विष्टे त्वा प्रजानां त्वाधिपत्याय आयुर्जयेन कल्पतां प्राणो जयेन कल्पतां चक्षुर्जयेन कल्पतां गुंसोत्रं जयेन कल्पतां वाग्जयेन कल्पतां मनो जयेन कल्पतां आत्मा जयेन कल्पतां ब्रह्मा जयेन कल्पतां ज्योतिर्जयेन कल्पतां गुंसुर्जयेन कल्पतां कृष्णं जयेन कल्पतां जयो जयेन कल्पतां मा स्तोमस्य चतुश्चरितसामच्च बृहच्चरदन्तरं च स्वदेवा अगन्मामृता अभूम प्रजापतेः प्रजा अभूम वेट् स्वाहा। हरिः ॐ मारीचं वाचं प्रपद्ये मनोजजुः प्रपद्ये साम प्राणं प्रपद्ये चक्षुः श्रोत्रं प्रपद्ये वागोजः यो मयि प्राणापानौ जन्मे छिद्रं चक्षुषो हृदयस्य मनसो वाति तृणं बृहस्पतिर्मे तद्दधातु सन्नो भवतु भुवनस्य जस्पतिः भूर्भुवः स्वः। कया नश्चित्रा भुवदूते सदा वृधः सखा कया सतिष्ठया वृता कस्त्वा सत्यो मदानामगुंहिष्ठो मत्सदन्धसः दृढाचिदा रुजे वसु अभिकुणः सखीनामविता जरित्रीणां मा सतं भवास्यूतिभिः कया त्वन्न ऊत्याभिप्रमन्दसे बृहन्न कया स्तोतृभ्य आभर इन्द्रो विश्वस्य राजति सन्नो अस्तु द्विपदे सञ्चतुष्पदे सन्नो मित्रः संवरुणः सन्नो भवत्वजमा सन्न इन्द्रो बृहस्पतिः सन्नो विष्णुरुक्रमः सन्नो वातः पवतागुं सन्नस्तपतु सूर्यः सन्नः कनिक्रददेवः पर्जन्यो अभिवर्खतु अहानि सम्भवन्तु नः सगुं रात्रिः प्रतिधीयतां। सन्न इन्द्राग्नि भवतामहोभिः सन्न इन्द्रा वरुणा रातहव्या सन्न इन्द्रा पूखणा वाजसातौ समिन्द्रा सोमा सुविताय सञ्जोः सन्नो देवीरभिष्टय आपो भवन्तु पीतये सञ्जोरभिस्रवन्तु नः स्योना पृथिविनो भवान् क्षरा निवेशनी यच्छानः सर्मसप्रथाः आपो हिष्ठामयो भुवस्तान ऊर्जे दधातना महेरणाय चक्षसे जो वः शिवतमो रसस्तस्य भाजयते हनः उसतीरिव मातरः तस्मा अरङ्गमामवो यस्य जिन्वथ आपो जनयथा च नः द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि धृते द्रिगुं हमा मित्रस्य मा चक्षुषा सर्वाणि भूतानि समीक्षन्तां मा मित्रस्याहं चक्षुषा सर्वाणि भूतानि समीक्षे मित्रस्य चक्षुषा समीक्षामहे धृते द्रिगुं हमायोक्ते सन्दृशिजीव्या संयोक्ते सन्दिजीव्या सम्मा नमस्ते हरसे शोचिखे नमस्ते अश्वचिखे अन्यास्ते अस्मत्तपन्तु हेतयः पावको अस्मभ्यगुं शिवो भव नमस्ते अस्तु विद्युते नमस्ते स्तनैनवे नमस्ते भगवन्नस्तु जतः स्वः समीहसे ततो यतः समीहसे ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः सुमित्रिया न आप ओखदयः सन्तु दुमित्रियास्तस्मै सन्तु जोस्मान् द्वेष्टिजं च भयं दिग्मः तच्चक्षुर्देव हितं पुरस्तात् शुक्रमुच्चरता पश्येम शरदः शतं जीवेम शरदः शतगुं शृणुयाम शरदः शतं प्रब्रवाम शरदः शतमरीणाः स्याम शरदः शतं भूयश्च शरदः शतात्। हरिः ॐ मा स्वस्ति न इन्द्रो वृद्धस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारिक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु पयः पृथिव्यां पय ओषधीगुपयो दिव्यन्तरिक्षे पयोधाः पयस्वतीः प्रदिशः सन्तु मयिजं मा विष्णोरराटमसि विष्णोः सप्तेस्थो विष्णोः स्यूरसि विष्णो ध्रुवोऽसि वैष्णवमसि विष्णवे त्वा अग्निदेवता वातो देवता सूर्यो देवता चन्द्रमा देवता वसवो देवता रुद्रा देवतादित्या देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता। ॐ सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः। भवे भवे नाति भवे भवस्व मां भवोद्भवाय नमः। वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः अघोरेभ्योऽथ घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु। रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो मा शिवो नाम स्वदितिस्ते पिता नमस्ते अस्तु मामाहि गुंसीः निवतयाम्यायुखेन्नात्याय प्रजननाय रायस्पोखाय सुप्रजास्त्वाय सुवीर्याय विश्वानि देव सवितर्दुरितानि परासुवा जद्भद्रन्तन्न आसुवा द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि सर्वेषां वा एकवेदानागुं रसो यत्साम सर्वेषामेवैनमे तद्वेदानागुं रसेनाभिकिञ्चति। ॐ शान्तिः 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 सुशान्तिर्भवतु सर्वारिष्टशान्तिर्भवतु। अनेन कृतेन श्रीरुद्राभिषेककर्मणा श्रीभवानी शङ्कर महारुद्रः प्रीयता नमः। श्री साम्ब सदाशिवार्पणमस्तु।